अथ ईश्वर स्तुति प्रार्थना उपासना मंत्र। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन् आसुव। ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेम। ॐ य आत्मदा बलदायस्य विश्व उपासते प्रशिषं यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम। ॐ यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव य ईशे अस्य द्विपदशतुष्पदः कस्मै देवाय हविषा विधेम। ॐ येन द्यौरुग्रपृथिवी च दृढ येन स्वहस्तभितं येन नाकः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेम। ॐ प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तनो अस्तु वयं स्याम पतयोरयीनाम्। ॐ सन्नो बन्धुर्जनिता सविधाता धामानि वेद भुवनानि विश्वा यत्र देवा अमृतमानशानास् तृतीये धामनध्यैरयन्त। ॐ अग्नेनय सुपथा राये अस्मान् विश्वानि देव वयुनानि विद्वान् युयोजस्म जुहुरान् मेनो भुजिस्थान्थे नमः उक्तिं विधेम। इति ईश्वर स्तुति प्रार्थना उपासना मंत्र।